ଜୟ ଜଗନ୍ନାଥ ଆଜ୍ଞା। हरी हरी बोला, हरी हरी बोला, हरी हरी बोला, हरी हरी बोला, हरी हरी बोला। आहे महाप्रभु। हरी बोल, हरी बोल, हरी हरी बोल, भद्रं कर्णेभिः शृणुयाम देवः, भद्रं पश्येमाक्षवीर्यजत्राः, श्रीरङ्गेष्टुवाग्स्तनोर्भिः व्यथेमहि देवहितं ददायुः। सदमिन्नो शरदो अन्ति देव जतरा नः सगरा जरसन्तनूनाम पुत्रासो यतरा पितारो भवन्ति मनो मधिया देवीकतर्जुगन्तोः अदिर्तिभ्योर अदिति अन्तरिक्रियामदिर्ति माता सपीतन्ति ब्रह्म शान्ति सर्वज्ञ शान्ति शान्तिरेव शान्तिः साम शान्तिरे। ॐ नमस्ते ब्रह्मण्यवपुरोत भिखवे नमः, बाहुभ्यामुतते नमः, जाते रुद्रशिवा तनोरघोर पापकाशिनी तया नस्तनुवसन्तमया गिरिसन्ताभिचाकशिः जामिकुं गिरिसन्तहस्ते विभक्त्यस्तवे शिवां गिरिस्रदाकुं कुरु मा पुरुषं जगत शिवेनं वचसा त्वां गिरिशाक्षा वदामसि यथा नः सर्वाणि जगदस्मद्सुमनाः असता अध्यवोचदधिवक्ता प्रथमो दिव्यगीतका ऐशान्यं योजन्यो धरातिः पराशुभा असो यस्ताम्र अरुण उत बभ्रु सुमङ्गलः जैतैनग्नो रुद्र अभितो दिक्पुत्रता सहस्रवेकास्यानुसङ्गति जाते हस्ते यमुरुचे बहुवते धनोः मयात्मा वृणतस्तमैकमया परिभुजः परिते खन्नो सते कुदे निसर्जासन्नारामुखशिवं सुमना भव। नमस्तो आयुधाय न तताय तव जिष्णवे।